ध्यानश्लोकं कृष्णवर्णां तु वाराहीं महिषस्तां महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्राभयान् वामे सूकरस्याम् भजाम्यहम् स्तुति नमोस्तु देवि वाराही जयैकारस्वरूपिणे जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराहि देवि त्वां च नमाम्यहं जयवाराहि विश्वेशि मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वां अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्टान् वाक्स्तम्भनकरी नमः नमस्तम्भिनितम्भे त्वां जृम्भे जृम्भिणि ते नमः रन्धे रन्धिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्वास्तम्भखरी वन्दे चित्तस्तम्भिनीते नमः चक्षुस्तम्भिनि त्वां मुख्यस्तम्भिनीते नमो नमः जगत्स्तम्भिनिवन्दे त्वं जिह्वा स्तम्भनकारिणी स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वस्यञ्च कुरुते योग्ने वाचात्मके नमः त चतुष्टयरूपे त्वां शरणं सर्वदा भजे होमात्मके फट् रूपेण जयाध्यानके शिवे देहि मे सकलान् कामान् वाराही जगदीश्वरी नमस्तुभ्यं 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 नमस्तु नमो नमः अनुग्रहस्तुति किं दुष्करं त्वयि मनोविष्यं गतायां किं दुर्लभं त्वयि विधानवधार्चितायां किं दुष्करं त्वयि प्रकृतिश्रुतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्